ओंकारोबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरुब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंगारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराण सप्तम स्कंध षष्ठ अध्याय। असुर बालक मानकु प्रह्लादंकर उपदेश। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरोर्गलितं फलं सुखमुखादमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुरसिका भुवि भावुकाः। प्रह्लाद उवाच कौमार आचरेत् प्राज्ञो धर्मान् भागवतानिह दुर्लभं मानुषं जन्म तदप्य ध्रुवमर्थसर्वम्। यदा हि पुरुषस्येह विष्णुपादोपसमर्पणं जदेश सर्वभूतानां प्रिय आत्मेश्वरः सुहृत्। सुखं वैन्द्रियकं दैत्या देहयोगेन देहिनां सर्वत्र लभ्यते दैवात् यथा दुःखं वदत्रतः। तत्प्रयासो न कर्तव्यो जत आयुर्व्यः न तथा विन्दते क्षेमं मुकुन्द चरणाम्बुजम्। ततो जतेत कुशल क्षेमाय भयमाश्रितः शरीरं पौरुषं यावन् विपद्येत पुष्कलम्। पुंसो वर्षशतं ह्यायुस्तदर्थं चाजितात्मनः निष्फलं यदसौ रात्र्यां शेतेन्धं प्रापितस्तमः। मुग्धस्य बाल्ये कौमारे क्रीडतो जातिविंशतिः जरया ग्रस्तदेहस्य जात्यकल्पस्य विंशतिः। दूरापुरेण कामेन मोहेन च बलीयसा शेषं गृहेषु शक्तस्य
प्रमोद्यस्यापयातिः को गृहेषु पुमान् शक्तम् आत्मानम् अजितेन्द्रियः स्नेहपाशैर्दृढैर्बद्धम् उत्सहेत विमोचितुम् कोऽन्वर्थतृष्णां विसृजेत् प्राणेभ्योऽपि जयीप्सितः जं कृण्यात्यशुभिप्रेष्टैस्तस्करः सेवको वणिक् कथं प्रियाया अनुकम्पिताया सङ्गं रहस्यं रुचिरांश्च मन्त्रान् सुहृत्सुतस्नेहस्नेहसितः शिशूनां फलाक्षराणामनुरक्तचित्तः पुत्रान् स्मरंस्ता दुहितुर्हृदया भ्रातॄन् श्वश्रुर्वान् पितरौ च दीनौ गृहान् मनुज्ञोरपरिच्छदांश्च वृत्तिश्च कुल्याः पशुभृत्यवर्गान् त्यजेत क्रोशस्फुटिद्वेहमानः कर्माणि लोभात् विवितृप्तकामः औपस्थ्यजैहं बहुमन्यमानः कथं विरज्येत दुरन्तमोहः कुटुम्बपोषाय व्यन्निजायुर्न बुद्धतीर्थं विहतं प्रमत्तः सर्वत्र तापत्रयदुःखितात्मा निर्विद्यते स्म स्वकुटुम्बरामः वित्तेषु नित्याभिनिविष्टचेता विद्वांस्तुतोषं परिवित्तहर्तृः प्रेतेह प्रत्ययः चाच्च जितेन्द्रियस्त दशान्तकामो हरते कुटुम्बी वित्तेषु नित्याभिनिविष्टचेता विद्वांस्तुतोषं परिवित्तहर्तृः प्रत्ययः चाच्चाप्यजितेन्द्रियस्त दशान्तकामो हरते कुटुम्बी विद्वान् पित्थं दनुजः कुटुम्बं पुष्पं स्वलोकाय न कल्पते वै जः स्वीयपारक्यविभिन्नभाव स्तमः प्रपद्येत यथा विमूढः जतो न कश्चित् को न कुत्रचिद्वा दिनः समात्मान् अमलं समर्थ विमोचितुं कामो दृशां विहारः क्रीडामृगोजनी गूढो विसर्गः ततो विदुरात् परिहृत्य दैत्येषु सङ्गं विश्वात्मकेषु उपेतो नारायणमादिदेवं सौमुक्तसङ्गैरिषितोपवर्गः न ह्यच्युतं प्रणीयतो वहायाशसुरात्मजः आत्मत्वात् सर्वभूतानां सिद्धत्वात् इह सर्वतः परावरेषु भूतेषु ब्रह्मन्तस्थावरादिषु भौतिकेषु विकारेषु भूतेष्वथ महत्सु च गुणेषु गुणसाम्ये च गुणव्यतिकरे तथा एक एव परो ह्यात्मा भवानीश्वरोऽव्ययः प्रत्यगात्मस्वरूपेण दृश्यरूपेण च स्वयं व्याप्यव्यापकनिर्देश्यो निर्देश्यो विकल्पितः केवलानुभवानन्द स्वरूपः परमेश्वर माययान्तर्हितश्चर्यते गुणसर्गया तस्मात् सर्वेषु भूतेषु दयां कुरुत सौहृदम् आसुरं भावमुन्मुच्य जया दुश्चर्यदोक्षजः तुष्टेत तत्र किमुलभ्यनन्ताद्ये किं त्रैर्गुणव्यतिकरादिह स्वसिद्धा धर्मादयः किं गुणेन च काङ्क्षितेन सारं जुषां चरणयोरुपवायुतां न धर्मार्थकाम इति जो अभिहितस्त्रिवर्ग इख्यात्रयी नयदमौ विविधा च वार्ता मन्ये तदेतद् अखिलं निगमस्य सत्यं स्वात्मार्पणं स्वसुहृद परमस्य पुंसः ज्ञानं तदेदम् अमलं दुरपावहामो नारायणो नरसखकिलनारदाय एकान्तिनां भगवत्तदकिञ्चनाकिञ्चनानां पादारविन्दरजसा कृतदेहिनां स्यात् श्रुतमेतत्तन्मया पूर्वं ज्ञानं विज्ञानसंयुतं
धर्मं भागवतं शुद्धं नारदात् देवदर्शनात् दैत्यपुत्रावचुः प्रह्लादत्वं वयं चापि नर्तिन्यं विद्महे गुरुम् एताभ्यां गुरुपुत्राभ्यां बालानामपि ईश्वरो बालस्यान्तः पुरस्तस्य महत्सङ्गो दुरन्वय छिन्दीन संशयं सौम्य सचेत् विश्रम्भकारणम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादानुचरित षष्ठोऽध्यायः भीमस्यापि रणे भङ्गुः मुनेऽपि मतिभ्रमम् यदि शुद्धम् अशुद्धं वा मम दोषो न विद्यते श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।